Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam, Dashakam 45, Sloka 10. Tava dadhi ghritam oshe. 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 Ghosha yosha jananam. Ghosha yosha jananam. Ghosha yosha jananam. तव दधिघृतमोषे घोषयोषा जनानां. तव दधिघृतमोषे घोषयोषा जनानां. तव दधिघृतमोषे घोषयोषा जनानाम्. अभजत हृदि रोषः. अभजत हृदि रोषः. अभजत हृदि रोषः. न अवकाशं न शोकः. न अवकाशं न शोकः. नावकाशं न शोकः. नावकाशं न शोकः. नावकाशं न शोकः. अभजत हृदि रोषो नावकाशं न शोकः. अभजत हृदि रोषो नावकाशं न शोकः. अभजत हृदि रोषो नावकाशं न शोकः. तव दधिघृतमोषे घोषयोषा जनानाम्. अभजत हृदि रोषो नावकाशं न शोकः. तव दधिघृतमोषे घोषयोषा जनानाम्. अभजत हृदि रोषो नावकाशं न शोकः. तव दधिघृतमोषे घोषयोषा जनानाम्. अभजत हृदि रोषो नावकाशं न शोकः. हृदयम् अपि मुषित्वा. हृदयम् अपि मुषित्वा. हृदयमपि मुषित्वा. हृदयमपि मुषित्वा. हृदयमपि मुषित्वा. हर्षसिन्धौ. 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 न्यधाः त्वं. न्यधाः त्वं. न्यधास्त्वं. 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 हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. स मम शमय रोगान्. स मम शमय रोगान्. स मम शमय रोगान्. वातगेहाधिनाथ. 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 स मम शमय रोगान्. वातगेहाधिनाथ. स मम शमय रोगान्. वातगेहाधिनाथ. स मम शमय रोगान्. वातगेहाधिनाथ. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. स मम शमय रोगान्. वातगेहाधिनाथ. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. स मम शमय रोगान्. वातगेहाधिनाथ. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. स मम शमय रोगान्. वातगेहाधिनाथ. तव दधिघृतमोषे घोषयोषा जनानाम्. अभजत हृदि रोषो नावकाशं न शोकः. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. स मम शमय रोगान्. वातगेहाधिनाथ. तव दधिघृतमोषे घोषयोषा जनानाम्. अभजत हृदि रोषो नावकाशं न शोकः. हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं. स मम शमय रोगान्. वातगेहाधिनाथ.
तव दधिघृतमोषे घोषयोषाजनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं स मम शमय रोगान् वातगेहाधिनाथ तव दधिघृतमोषे घोषयोषाजनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं स मम शमय रोगान् वातगेहाधिनाथ तव दधिघृतमोषे घोषयोषाजनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं स मम शमय रोगान् वातगेहाधिनाथ तव दधिघृतमोषे घोषयोषाजनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं स मम शमय रोगान् वातगेहाधिनाथ